नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि नमामि देवं परमव्ययं तं उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि नमामि कल्याणोचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरी प्रेमव्ययं तं नमामि नित्यं शर्मक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशमालो नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्वतीतं नमामि तं पापहारं नमामि नमामि विश्वस्य हिते रतं तं नमामि रूपाणि बहुनि दत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि विघ्नेश्वरं सम्प्रति हव्यकव्यं तथागतिं लोक सदाशिवो यः